भवतां समेषामपि हार्दं हार्दं स्वागतमस्ति। ध्वनिः गच्छति? भवतां समेषामपि अद्यतनकक्षायां हार्दं हार्दं स्वागतमस्ति। गतदिवसे यावत् पठितवन्तः ततः वयम् अग्रे चलिष्यामः। गतदिवसे वयं सम्भावनार्थे विद्यर्थे च विधिलिङ्गलकारस्य वाक्यप्रयोगं दृष्टवन्तः। परस्मैपदिनां धातूनां यथा भूधातोः स्वगमधातोः एव अस्ति गच्छेत् गच्छेतां गच्छेयुः गच्छेः गच्छेतं गच्छेत गच्छेयं गच्छेव गच्छेम। ततः परं वयं अनन्तरं वयं पठितवन्तः, नाम इतः पठिष्यामः, एतत् न पठितवन्तः। अजन्तपुल्लिङ्गशब्दाः, अजन्तपुल्लिङ्गशब्देषु तत्र के के शब्दाः सन्ति पश्यामः। राम मोहन सोहन अकारांत पुल्लिंग शब्दाः। हरि कपि ऋषि मुनि कारांत पुल्लिंग शब्दाः। गुरु साधु भानु कारांत पुल्लिंग शब्दाः। च पितृभ्रातृ ऋकारांत पुल्लिंग शब्दाः। स्वयंभू शुभ्रू उकारांत क्षम्यतां पुल्लिंग शब्दाः उकारांत पुल्लिंग शब्दाः। इदानीं द्वितीया विभक्तेः रूपाणि कथं चलन्ति क्रमशः अकारान्ते इकारान्ते उकारान्ते ऋकारान्ते उकारान्ते च अत्र वयं पश्यामः। यथा अत्र अस्ति अकारान्तः, तर्हि अकारान्तस्य रूपं चलति द्वितीया विभक्त्याम्। अत्र रामं रामौ रामान्। बालकः बालक इति अस्ति, बालकं बालकौ बालकान्। छात्र छात्रं छात्रौ छात्रान्। नाम अम् औ आन् एवं तत्र योजयित्वा द्वितीया विभक्तेः तत्र त्रिषु वचनेषु एवं रूपाणि भवन्ति। यथा सोहन अस्ति सोहनं सोहनौ सोहनान्। मोहन अस्ति तदा किं भविष्यति? वदन्तु भवन्तः। मोहनं मोहनौ मोहनान्। रामम् एव अत्र अस्ति, चिन्तयतु, देवेश इति रूपम् अस्ति न, तर्हि कथं चलिष्यति अस्य रूपं द्वितीया विभक्त्यां? देवर्षि देवेश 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 रामं वद। तो कथं चलिष्यति अहं न जानामि न, रामं वद। हाँ देव देवं देवौ देवान्। देवेश इति देवी देवेश देवेशौ देवेशं देवेशं देवेशौ देवेशौ देवेशान्। देवेशान्। सम्यक्। अग्रे इदानीम् इकारान्तमध्ये यदा आगच्छामः तथा तत्र भवति कविं कवि कवीन्। तत्र अस्ति, अत्र अम् इ नाम यत् इकारान्तम् अस्ति तर्हि दीर्घाय इकारान्तं कुर्मः, उकारान्तम् अस्ति तदा दीर्घ उकारान्तं कुर्मः। एवमेव अनन्तरम् ईन्, अत्र ईन् भविष्यति, अत्र अस्ति तदा ऊन् भविष्यति। तर्हि कविं कवि कवीन्। मुनि अस्ति तदा मुनिं मुनि मुनीन्। मुनिं मुनि मुनीन्। मुनिं मुनि मुनीन्। ऋषि अस्ति तदा ऋषिं ऋषि ऋषीन्। अग्रे अस्ति उकारान्त शब्दाः, यथा साधुं साधु साधून्। गुरु अस्ति तदा किं भविष्यति? देवेश महोदय भवान् वदतु। गुरुं गुरु गुरून्। गुरुं गुरु गुरून्। सम्यक्। चलतु। आनु इति रूपं लिखितम् अस्ति, लक्ष्मी महोदय किं भविष्यति द्वितीया विभक्त्यौ? द्वितीया विभक्तौ किं भविष्यति? लक्ष्मी महोदय ध्वनि गच्छति? अस्तु, गौरव महोदय। नहीं, किस पे बनाना? गुरु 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 गुरून्। गुरुं गुरु गुरून्। अस्तु, सम्यक्। अग्रे अस्ति ऋकारान्त, तर्हि अत्र ऋकारान्तस्य भवति पितरं पितरौ पितॄन्। भ्रातृशब्दस्य भ्रातरं भ्रातरौ भ्रातॄन् एवमेव तत्र भवति।
अत्र अग्रे अस्ति स्वयंभू नाम ऊकारान्त पुल्लिङ्ग शब्दाः अजन्त पुल्लिङ्ग शब्दाः तत्र स्वयंभुवं स्वयंभुवौ स्वयंभुवः एवमेव शुभ्रु इत्यस्यापि तथैव भविष्यति। इदानीं वयं वाक्याभ्यासं द्वितीया विभक्तेः कुर्मः। देवः अस्ति बालकः नमति। तर्हि अत्र देवः यत्र अस्ति अत्रैव द्वितीया विभक्तिं कुर्मः। यत् प्रथमं वाक्यमस्ति अस्मिन्नेव। तर्हि बालकः देवं नमति। बालकः नमति। कः अस्ति? देवः अस्ति। तर्हि कं नमति? देवं नमति। बालकः देवं नमति। एवमेव अस्ति बालिका गच्छति। बालिका गच्छति कुत्र गच्छति? आपणः अस्ति तर्हि आपणम् आपणं गच्छति। बालिका आपणं गच्छति। रोटिका अस्ति। महोदय बालकः देवं नमति या देवाय नमति? अत्र किं लिखितम् अस्ति? नहीं, अत्र तो देवं नमति लिखितं। बट गणेशाय नमः तत्र किं लिखितमस्ति? नमः। तर्हि नमः अच्छा। स्वस्ति स्वाहा स्वधा अलम वसत् इति सम्पदानां अच्छा। योगे चतुर्थी। अन्यत्र नमस्करोति नमति नमामि अन्यत्र सर्वत्र द्वितीया। युवकः खादति रोटिका अस्ति। आम् न इत्यस्य मध्ये आवश्यकता नास्ति, पर्याप्तं। युवकः खादति रोटिका अस्ति। रोटिका रोटिकां किं भविष्यति वाक्यं? वदन्तु। युवकः रोटिकां खादति। युवकः रोटिकां खादति। गीतम् अस्ति माता गायति। देवेश महोदय वदतु। देवेशः अभिषेक लखेरा महोदय। माता गीतं गायति। माता गीतं गायति। आनंद कुमारी कैप्टन महोदय अग्रिमं वाक्यम्। आम् महोदय। शिक्षकः श्लोकं वदति। शिक्षकः श्लोकं वदति। सीता महोदय। रामः वनं गच्छति। रामः वनं गच्छति। सम्यक्। मधुबाला महोदय। जी, भगिनी भोजनं पचति। भगिनी भोजनं पचति। अस्तु। गौरव महोदय। छात्रः विद्यालयं गच्छति। छात्रः विद्यालयं गच्छति। सम्यक्। सुनील महोदय। आं महोदय। वाक्यं वदतु एकं। महोदय स्वयमेव वदतु। स्वयमेव इच्छति चेत् स्वयमेव वदतु, अन्यथा अन्तिमं वाक्यम् अस्ति, पुस्तकम् अस्ति, छात्रः पठति। भक्तः मन्दिरं गच्छति। भक्तः मन्दिरं गच्छति। सम्यक्, समीचीनम्। आनन्दकुमारी कैप्टन महोदय। चालकः कारयानं चालयति। चालकः कारयानं चालयति। लक्ष्मी महोदय। किं वाक्यं? वाक्यं द्वितीया विभक्तेः वाक्यं। यत् इदानीं पठति। पिता अंतर्जाल समस्या बहु अस्ति महोदय। अस्तु, अग्रे चलामः। इदानीं तृतीया विभक्तेः वाक्याभ्यासं कुर्मः। दण्डः दण्डेन। क्रमशः एकवचने द्विवचने बहुवचने च वयं पश्यामः। दण्डेन दण्डाभ्यां दण्डैः। वृद्धः दण्डेन चलति। क्रीडकौ दण्डाभ्यां क्रीडतः। बालाः वा क्रीडकाः दण्डैः क्रीडन्ति। दण्डेन दण्डाभ्यां दण्डैः। चषकेन चषकाभ्यां चषकैः। चमसेन चमसाभ्यां चमसैः। तालेन तालाभ्यां तालैः। पादः
पादेन शिक्षकः पादेन प्रहरति बालः पादाभ्यां चलति कश्चिदेवं तु नास्ति पादेन चलति पादाभ्यां चलति उभौ पादाभ्यां पादाभ्यां। उभौ पादेन चलति पादाभ्यां इत्युक्ते येनाङ् विकारः इति सूत्रेण यस्मिन् अङ्गे विकारः भवति तत्र तृतीया विभक्तिः भवति तर्हि तत्रापि भविष्यति किन्तु अनेन ज्ञायते यद् विकारः अस्ति अक्षणाकाणः कट्याकुब्जः पादेन खञ्जः हस्तेन लुञ्जः एवमेव शिरसा खल्वाटः तत्र अत्र आगच्छामः पादेन पादाभ्यां पादैः अत्र तृतीया विभक्तेः अत्र पदानि दत्तानि सन्ति त्रिषु वचनेषु दण्डः दण्डेन दण्डाभ्यां दण्डैः इदानीमहं पदं वदामि भवन्तः तृतीया विभक्तेः त्रिषु वचनेषु उच्चारयन्तु हस्तः हस्तेन पादः घटः घटेन बालकः कच्चित् शीघ्रमपि न भवेत् यथा मुक्तवान् अनुशासनपूर्वकं पठनीयं सर्वे मिलित्वा पठन्तु कश्चित् बहु शीघ्रं पठति किमर्थं शीघ्रं पठति पूर्वं पठित्वा किमपि न मिलिष्यति अत्र मिलित्वा पठन्तु आपणवद् व्यवहारः न स्यात् अत्र तु आसीत् तृतीया विभक्तेः लिङ्गे इदानीं वयं स्त्रीलिङ्गे पश्यामः स्त्रीलिङ्गे यथा रमया रमाभ्यां रमाभिः बाला इत्यस्य छात्रा स्वीकुर्मः बाला तु अत्र दत्तमस्ति छात्रा छात्रया छात्राभ्यां छात्राभिः लेखिका लेखिकया लेखिकाभ्यां लेखिकाभिः तथैव अत्र लता इति रूपम् अस्ति लता इत्यस्य किं भविष्यति त्रिषु वचनेषु लतया लताभ्यां लताभिः बाला बालया बालाभ्यां बालाभिः सम्यक् राधा राधया राधाभ्यां राधाभिः अग्रे अस्ति इकारान्तस्य स्त्रीलिङ्गस्य रूपाणि अत्र चलति मत्या मतिभ्यां मतिभिः नाम मत् इति अस्ति तस्मिन् इकारान्तं त्यजामः अनन्तरं या योजयन्ति तर्हि मत्या धूलि धूल्या बुद्धि या अनन्तरं यत् प्रातिपदिकं मति अस्ति तस्मिन्नेव भ्यां योजयामः मतिभ्यां धूलिभ्यां बुद्धिभ्याम् इत्यादिकम् अन्ते बहुवचने हि तर्हि मत्या मतिभ्यां मतिभिः धूलि इत्यस्य धूल्या बुद्धि बुद्ध्या अग्रे इदानीम् आगच्छामः वयम् इकारान्त स्त्रीलिङ्गं प्रति इकारान्त स्त्रीलिङ्गे कथं भवति यथा अत्र अस्ति नदी नद्या यथा तत्र मत्या आसीत् तथैव अस्ति अत्र किमपि परिवर्तनं नास्ति नदीति अनन्तरं या नद्या गौरी गौर्या गौर्या लक्ष्मी लक्ष्म्या पार्वती पार्वत्या घटी घट्या दूरवाणी दूरवाण्या शोधनी शोधन्या
एवं प्रकारेण अत्र चलति। अनन्तरं यथा तत्र इकारान्ते आसीत् तथैव अत्रापि अस्ति। मूलप्रातिपदिके नामिति योजयन्तु तृतीया चतुर्थी पञ्चमी भविष्यति इति वचनं। तर्हि नदीभ्यां गौरीभ्यां लक्ष्मीभ्यां पार्वतीभ्याम् इत्यादिकम्। अनन्तरम् अस्ति तस्मिन् बहुवचने इः इति योजयन्तु। अनेन अत्र भविष्यति बहुवचनस्य रूपाणि। तत्र गतदिवसे किञ्चित् ममापि सन्देहः आसीत्, किन्तु अहम् एकम् अशुद्धं किञ्चित् अहं कृतवान् आसम्। तदहं चिन्तयामि एकवारं तदपि बोधयामि। मध्ये काचित् अशुद्धिः जाता आसीत्। कुत्र आसीत् इति दर्शयामि। अत्र मन्ये तिसॄणाम् अहं कृतवान् आसम् किम्? अत्र यत् तिसॄणां कृतवान् आसम्, अत्र स्त्रीलिङ्गे दीर्घत्वं तत्र न भवति न, तर्हि तत्र डिलीट्। तिसॄणाम् तत्र तथैव चतस्रीणां न, स्त्रीणां तत्र न भविष्यति। बहुवचने नाम त्रि तथा चतुर् एतेषां स्त्रीलिङ्गे दीर्घत्वं तत्र न भवति। चतस्रीणां न चतस्रीणामेव। इतोपि किमपि आसीत् वा न? इतोपि तु नासीत्, एतावदेव न। तर्हि तस्मिन् भवन्तः एतत् सम्यक् कुर्वन्तु। PDF मध्ये प्रेषयिष्यामि, भवन्तः स्मरणमेव न कारयन्ति, तदर्थम् अहम् अनन्तरं विस्मरामि। तस्य पुनः वाचनं कारयिष्यामि। एवम् अभवत्। इदानीं वयं क्रमशः ज्ञातवन्तः कथं रूपाणि चलन्ति, कथं रूपाणि भवन्ति। इदानीं वाक्यप्रयोगं कृत्वा पश्यामः। पूर्वं द्वितीया विभक्तेः, यथा लतिका श्रीमद्भगवद्गीता श्रीमद्भगवद्गीतां पठति, गीता गीतां, कथा कथां, लतिका कथां पठति। यदा आवश्यकता न भवति कस्मादपि ध्वनिः आगच्छतु। कस्य उद्घटितमस्ति? देवेश महोदय म्यूट करोतु। हाँ महोदय। यदा आवश्यकता नास्ति तदा म्यूट भवन्तु। मधुबाला महोदय, खटर खुटुर भवति न, यदा खरखरायते तदा मम ध्यानभग्नं भवति। यदा सर्वेषां कृते भवति तदा उद्घाटयन्तु। लतिका कथा कथां, लतिका कथां पठति, संहिता संहितां, पत्रिका पत्रिकां, कविता कवितां, सूचना सूचना। नाम आकारान्त स्त्रीलिङ्गे कथं भवति, एवमेव ईकारान्त स्त्रीलिङ्गे अपि भवति। यदि नदी घटी, लतिका घटीं स्वीकरोति, घटी घटीं, शोधनी शोधनीं, चाशनी चाशनीं, दूरवाणी दूरवाणीं, लतिका दूरवाणीं ददाति। अत्र द्वितीया विभक्तेः वाक्यप्रयोगं कृत्वा वयं वदिष्यामः। कः कः वदिष्यति? इदानीम् ईकारान्तस्य एकवारं वाक्यं दर्शयामि। यथा मालिनी सम्मार्जनी सम्मार्जनीं नयति, अंकनी अंकनी, मालिनी अंकनीं नयति, मालिनी कर्तरीं नयति, मालिनी शोधनीं नयति। तत्र क्रियापदेषु किमस्ति?
प्रयोगं नाम भिन्न भिन्न प्रयोगं कर्तुं शक्नुमः। मालिनी शोधनीं स्वीकरोति, मालिनी द्रोणीं ददाति, मालिनी कूपीं नयति, एवमेव प्रयोगं कर्तुं शक्नुमः। कूपीं गच्छति इत्यादिकम् एवं न भविष्यति न, कूपी को जाती है, तत् समीचीनं नास्ति, अतः तद् विचिन्त्य एव वक्तव्यं वाक्यम्। इदानीं ज्योत्स्ना महोदय वाक्यं वदिष्यति। मालिनी कर्तरीम् आनयति। मालिनी कर्तरीम् आनयति, सम्यक्। गौरव महोदय। मालिनी शोधनीं नयति। मालिनी शोधनीं नयति। हाँ, अग्रे देवेश महोदय। मालिनी द्रोणी नयति। द्रोणी न, द्रोणीं नयति। हाँ महोदय। मालिनी द्रोणीं नयति। मधुबाला महोदय। यः उक्तवान् हस्तम् अधः कुर्यात्। मधुबाला महोदय। लक्ष्मी महोदय मालिनी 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 द्रोणी द्रोणीं भरति। भरति, पूरयति। भरति भरति न, पूरयति। हाँ, पूरयति, द्रोणीं पूरयति। द्वितीया तत्र भविष्यति। लक्ष्मी महोदय, भवत्याः ध्वनिः न आगच्छति, अन्तर्जालीय समस्या स्यात्। तावत् अभिषेक महोदय। मालिनी सम्मार्जनीं अरे मालिनी नयति। त्यजन्तु इदानीं, मालिनी के अलावा और दूसरे किसी को भी लिख मालिनी सम्मार्जनीं नयति। केवलं मार्जनी एव मार्जनं करिष्यति किं? भवान् न करोति? अन्येषामपि नामानि हाँ महोदय करोति। अन्येषामपि नामानि स्वीकुर्वन्तु, केवलं मालिनी एव किमर्थम्? एकाकिनी करिष्यति कार्यं। मनोज महोदय, भवान् वदतु। मालिनी सम्मार्जनीं नयति। मालिनी ही लेके जाएंगे, जो कुछ करना है। अस्तु। लतिका गीतां पठति। मालिनी लतिकां त्यक्त्वा अन्यानि पदानि न सन्ति भवतां पार्श्वे। रीता महोदय, अरे यत्र सन्ति तेषामेव नामानि स्वीकुर्वन्तु। शिक्षा राधा गीतं गायति। किम्? अहं पत्रिकां पठामि। भवती पत्रिकां पठति, अस्तु, सम्यक्। रीता महोदय, पुनः वदतु वाक्यम्। राधा गीतं गायति। राधा गीतं गायति, अस्तु, भवती स्त्रीलिङ्गे गतवती, चिन्ता मास्तु। शिक्षा नायक। पुत्री जनिता भवति। पुत्री फलं कर्तयति। पुत्री फलं कर्तयति, अस्तु। जननीं प्रति गच्छति। जननीं प्रति गच्छति, अस्तु, सम्यक्। द्वितीयम्। इदानीं तृतीया विभक्ति मध्ये आगच्छामः। छुरिका छुरिकया। महिला छुरिकया शाकं कर्तयति। महिले छुरिकाभ्यां शाकं कर्तयतः। महिलाः अथवा पाचिकाः, पाचकाः, पाचकः अपि अस्ति मन्ये। अत्र पाचकः, अत्र पाचिका न आवश्यकं नास्ति। पुरुषा महिलाः एव निर्माणं कुर्वन्ति। बहुषु स्थानेषु रेस्टोरेंट मध्ये गच्छामः न, अधिकाधिकाः पुरुषाः एव निर्मान्ति। तर्हि पाचकाः छुरिकाभिः शाकानि कर्तयन्। छुरिकया छुरिकाभ्यां छुरिकाभिः। द्विचक्रिका द्विचक्रिकया। युवकः द्विचक्रिकया ग्रामं गच्छति, आपणं गच्छति। युवकौ अथवा क्रीडकौ, धावकौ, धावकौ अथवा प्रतियोगितारौ, प्रतियोगितायां ये गच्छन्ति न,
तत्र सैकल् रेस् निमित्तं तर्हि क्रीडकौ द्विचक्रिकाभ्यां गच्छतः क्रीडकाः द्विचक्रिकाभिः गच्छन्ति वा क्रीडन्ति यत्किमपि इदानीं छुरिकया छुरिकाभ्यां छुरिकाभिः अत्र तृतीया विभक्तेः वाक्यप्रयोगं त्रिषु वचनेषु वयं पूर्वं पदस्तरे करिष्यामः अनन्तरं वाक्यानि वदिष्यामि तर्हि सञ्चिका वदन्तु सर्वेपि सञ्चिका संचिकया संचिकया संचिकाभिः बालिका बालिका बालिकया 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 बालिकाभिः नासिका नासिका नासिकया नासिकाभिः द्विचक्रिका द्विचक्रिकया शय्या शय्यया अन्ये सर्वे जानन्ति एव तस्मिन् विषये अतः अधिकं न कुर्मः अग्रे अस्ति लेखनी लेखन्या लेखनीभ्यां लेखनीभिः युवकः लेखन्या लेखं लिखति छात्रे लेखनीभ्यां पत्रे लिखतः छात्राः अथवा बालिकाः लेखनीभिः परीक्षां लिखन्ति लेखनीभिः परीक्षामपि त्यजन्तु तदा लेखनीभिः लिखन्ति छात्राः अथवा बालकाः परीक्षकाः लेखनीभिः लिखन्ति इदानीं जननी इत्यस्य पश्यामः तदा जनन्या जननीभ्यां जननीभिः तर्हि भगिनी इत्यस्य किं भविष्यति भगिनीभिः पुत्री पुत्र्या अंकनी द्रोणी अस्ति तु गीतं गीतं गातुम् इदानीं तथा समयः नास्ति तृतीया विभक्तेः प्रयोगः कुत्र कुत्र भवति एकं तु यत्र साधनं भवति न येन माध्यमेन किमपि कुर्मः यथा फेनकेन स्नानं करोति लेखन्या लिखति न तर्हि तत्र किमस्ति साधनमस्ति यत्र अनेन साधनेन वयं कार्यं कुर्मः अतः तत्र तृतीया विभक्तिः अस्ति अथवा सहयुक्ते प्रधाने इत्यनेन यः अप्रधानं यत्र भवति तत्र सहयोगे तृतीया विभक्तिः भवति अथवा सह समं साकं सार्धम् एतेषां पदानां योगे या किन्तु वस्तूनि भविष्यन्ति तदा तत्र न कुर्मः बहवः किं कुर्वन्ति सः लेखन्या सह अथवा फेनकेन सह स्नानं करोति फेनकेन सह न फेनकेन एव पर्याप्तमस्ति फेनकेन सह किमर्थं स्नानं करोति द्रोण्या जलं स्वीकरोति तर्हि तत्र द्रोण्या सह एवं तत्र योजनस्य आवश्यकता नास्ति दूरवाण्या वार्तालापं करोति
अरे दूरवाण्या सह, दूरवाणी के साथ बात, फोन के साथ बात कर रहे हैं, तो फोन से पर्याप्तम दूरवाण्या वार्तालापं करोतु। इदानीं भवन्तः एकम् एकं वाक्यं वदन्तु। ये न वक्तुम् इच्छन्ति ते पूर्वं हस्तम् अधः अपि कुर्वन्तु, अतः वदामि उक्त्वा साक्षात् हस्तः भवताम् अधः भवेत्, अन्यथा अहं तु नाम स्वीकरोमि एव। तर्हि पुनः एकवारं भवताम् अधः करोमि। शिक्षा नायक भवती वदतु। छात्रा कूप्या जलम् आनयति। छात्रा कूपीभ्यां जलम् आनयति। छात्रा कूपीभिः जलम् आनयति। सम्यक्। एका छात्रा तत्र कूप्यापि आनयितुं शक्नोति, कूपीभ्यामपि कूपीभिः अपि, अनन्तरं द्विवचनेपि बहुवचनेपि तथा प्रयोगं कर्तुं शक्नुमः कर्तृपदे। मधुबाला महोदय। जी महोदय। छात्रा लेखन्या लिखति। छात्रौ लेखनीभ्यां लिखतः। छात्रा लेखनीभिः लिखन्ति। ज्योत्सना महोदय। ज्योत्सना महोदय। अस्मि। जननी पुत्र्या सह आपणं गच्छति। सम्यक्। सः प्रयोगः भवति। सम्यक्। अग्रे। अहं लेखनीभ्यां लिखामि। सम्यक् अस्ति। सम्यक् सम्यक्। बहुवचनेपि वदतु, द्विवचने उक्तवती तदा। मम पार्श्वे त्रयः दूरवाण्यः अस्ति। त्रयः दूरवाण्यः कथं? तिस्रः दूरवाण्यः सन्ति। तिस्रः दूरवाण्यः सन्ति। एवं भवती वदतु न, अहं दूरवाणीभिः वार्तालापं करोमि। इदानीं वदिष्यति अभिषेक लखेरा महोदय। छात्रः सूच्याभ्यां निर्माणयतः। किम्? छात्रः सूचीभ्यां निर्माणयति या निर्माणयतः। का करोति किम् अहं न अवगतवान्। वक्तुं किम् इच्छसि भवान्? त्वं वक्तुं किम् इच्छसि? छात्र सूची का निर्माण करता है। तर्हि छात्रः सूच्याः निर्माणं करोति न? अत्र सूच्या न, अत्र सूच्यां यदस्ति न, सूच्या कस्यचित् नाम स्वीकरोति न, सूची से देख करके किसी का नाम लिखना करना। चलो इदानीं सुनील महोदय। महिला युवत्या सह गच्छति। महिला युवत्या सह गच्छति। महिला युवतीभ्यां सह गच्छति। महिला युवतीभिः सह गच्छति। सम्यक्। अग्रे चलामः। एतत् गीतं कश्चित् गातुम् इच्छति चेत् प्रथमां पङ्क्तिमेव गायेत्। जानाति कश्चित् शिक्षे? हाँ महोदय। कन्दुकेन क्रीडन्ति बालिकाः। कन्दुकेन क्रीडन्ति बालिकाः। पश्य पश्य क्रीडन्ति बालिकाः। पश्य पश्य क्रीडन्ति बालिकाः। इदं कन्दुकं गुरुणा दत्तम्। इदं कन्दुकं गुरुणा दत्तम्।
दत्तं पुरुणा इति बहु मह्यं तु शीघ्रं न। इदं क्रीणार्थं कन्दुकं पुरुणा दत्तम्। इदं कन्दुकं पुरुणा दत्तम्। मह्यं तु क्रीडार्थम्। अपसर अपसर अत्र नातिष्ठ। अपसर अपसर अत्र नातिष्ठ। गच्छ त्वं पठनार्थम्। कन्दुकेन क्रीडन्ति बालकाः। पश्य पश्य क्रीडन्ति बालकाः। एवम् अत्र भविष्यति। द्वितीयां यत् पंक्ति अस्ति तेन एवमेव भवन्तः पठितुं शक्नुवन्ति। अनियर् प्रत्ययः। इदानीं वयम् अनियर् प्रत्ययम् अद्य पठिष्यामः। अद्य मन्ये 29 भवतां तत्र 29तमे दिनाङ्के बौद्धिकसत्रं भविष्यति, प्रेरणासत्रम्। अनेन सूत्रमाध्यमेन लिङ्कमाध्यमेन एव भविष्यति परश्वः। तत्र महान्तः विद्वांसः सन्ति ये कास्याः सम्प्रति नाम अस्ति तेषां नामानि सन्ति तेषां प्रोफेसर चतुर्वेदी महाभागाः, धर्मदत्त चतुर्वेदी महाभागाः। एते तत्र तिब्बती उच्च शिक्षा संस्थानम् अस्ति काश्यां सारनाथे, तत्रैव आचार्याः सन्ति। बहु सम्यक् कवयः, आशु कवयः। एतेषां भवन्तः यदा ध्वनिं श्रोष्यन्ति न, बहु आनन्दः आगच्छति। बहु आनन्देन महोदयः वदति। यदा वदति नाम यदि भवन्तः छन्दस मम छन्दसः कार्यशालायाः चलचित्रं दृष्टवन्तः अथवा तस्मिन् प्रतिभागं कृतवन्तः तर्हि तत्र भवन्तः द्रष्टुं शक्नुवन्ति कथम् आनन्देन पाठयति महोदयः। श्रुत्वा नाम बहु आनन्दः आगच्छति। भवन्तः एतस्य अनुभवं करिष्यन्ति। तर्हि अहं चिन्तयामि भवन्तः निश्चयेन आगच्छन्तु तथा अन्येषामपि योजनं तस्मिन् कुर्वन्तु। अत्र अनियर् प्रत्ययः अस्ति। अनियर् प्रत्ययस्य प्रयोगः कथं भवति इति वयं यदा सर्वप्रथमं पश्यामः तर्हि अनियर् इति अस्ति, तस्मिन् अनीय एव अवशिष्टं भवति। नाम रकारस्य लोपः भवति। अनीय प्रत्ययः अस्ति कृत प्रत्ययान्तर्गते आगच्छति, तथा च चाहिए अथवा योग्य अर्थे भवति। ना तुम्हें ये कार्य करना चाहिए अथवा तुम इसके योग्य हो। एवं तु या अयं प्रत्ययः या धातुः भवति क्रियायाः मूलरूपेण तस्मिन् योजयित्वा विशेषणरूपेण अस्य प्रयोगः भवति। तथा च अस्य प्रयोगः कर्तृवाच्ये न भवति, कर्मवाच्ये अथवा भाववाच्ये भवति। यदा भाववाच्ये भवति तदा सर्वदा तु नपुंसकलिङ्गे एव। तर्हि नपुंसकलिङ्गवदेव तत्र करणीयं, गमनीयं, खादनीयं, पाचनीयम् इत्यादिकं भविष्यति। यदा कर्मवाच्यं भविष्यति तदा कर्मणः अनुसारं त्रिषु लिङ्गेषु तस्य रूपाणि चलिष्यन्ति। इदानीं तु एवम् अभवत् यथा अच्छा तत्र तब्यत् तब्य अनीयरः नाम तब्यत् प्रत्ययः तब्य प्रत्ययः अनीय प्रत्ययः प्रायः समानार्थकाः एव सन्ति। अतः अत्र किञ्चित् कश्चित् भेदः भवति। अहं कुत्रापि लिखितवान् आसम्, इदानीं विस्मरामि, किन्तु प्रायः नाम अधिकाधिकं तत्र परिवर्तनं न भवति। एवं ज्ञातुं शक्नुमः यत् तत्र अनियर् प्रत्ययः तब्यत् प्रत्ययस्य समानार्थकः एव। तस्मात् कारणादेव तब्यत् तब्यानीयरः इति सूत्रं तत्र दत्तम् अस्ति व्याकरणशास्त्रे। इदानीं यतोहि भाववाच्ये नपुंसकलिङ्गे एव भवति, अत एव अत्र नपुंसकलिङ्गे एव आरम्भे दत्तमस्ति। तर्हि नपुंसकलिङ्गे किं भविष्यति? नपुंसकलिङ्गे तत्र
क्षम्यतां भाववाच्ये नपुंसकलिङ्गे भविष्यति तर्हि यथा करणीयं तर्हि कार्यं करणीयं श्रवणं करणीयं मननं करणीयं लिट् प्रत्ययस्य प्रयोगः भविष्यति तदा तत्र तु सर्वत्र भविष्यति एव न अथवा यत्र कुत्रापि तत्र अस्ति नाम नपुंसकलिङ्गस्य प्रयोगः सर्वत्रापि एवमेव परिवर्तनं भविष्यति भोजनं करणीयं स्नानं करणीयं रक्षणं करणीयम् अत्र भवन्तः किं कर्तुं शक्नुवन्ति तेन तया न बालकेन यथा बालकेन कार्यं करणीयं तेन भक्तेन श्रवणं करणीयम् अर्चकेन अर्चकं मन्दिरं गच्छति खलु तर्हि अर्चकेन दर्शनं करणीयं भक्तेन दर्शनं करणीयं दर्शनार्थं गच्छन्ति न भक्त के द्वारा दर्शन करना चाहिए न वैज्ञानिकेन सर्जनं करणीयं वैज्ञानिक के द्वारा साइंटिस्ट के द्वारा सर्जन न आविष्कार खोज रिसर्च करना चाहिए धनिकेन दानं करणीयं न एवमेव भवन्तः अत्र वाक्यं वक्तुं शक्नुवन्ति अवगतवन्तः खलु बहु कठिनं नास्ति क्लिष्टम् अत्र किमपि नास्ति केवलम् अत्र इतोपि आगच्छामः यतोहि मिलित्वा तत्र अनन्तरं भवन्तः वक्तुं शक्नुवन्ति अत्र अस्ति करणीयः नाम पुल्लिङ्गे यदा भवति यदा कर्म पुल्लिङ्गे भवति यथा प्रचारः प्रचारः अत्र अस्ति सः प्रचारं करोति न सः प्रचारं कुर्यात् तो कुर्यात् चाहिए इत्यर्थे अभवत् उसे प्रचार करना चाहिए अनन्तरं किन्तु सः प्रचारं कुर्यात् अनन्तरं यदा तत्र भाववाच्ये अथवा कर्मवाच्ये निर्मामः कर्मवाच्ये कर्म भविष्यति तदा तत्र तेन प्रचारः करणीयः तर्हि प्रचारः कर्म अस्ति कर्मणः अनुसारं तत्र क्रियायाः निर्धारणं भवति कर्मवाच्यं भाववाच्यं विषये अस्मिन् जानन्तु भाववाच्ये तत्र कर्म न भवति अतः सर्वदा नपुंसकलिंगे भाववाच्य में कर्म नहीं होगा और सर्वदा नपुंसकलिंग में क्रिया रहेगी कर्ता आपका सदैव तृतीया विभक्ति में रहेगा अब एक वचन द्विवचन बहुवचन कोई भी हो सकता है अब किंतु एक वचन द्विवचन बहुवचन से उसके कर्म पर कोई प्रभाव नहीं पड़ना है कर्म एक वचन में होगा तो उसकी क्रिया भी एक वचन में होगी कर्मणानुसारिणी क्रिया तत्र भवति अतः प्रचारः तर्हि करणीयः अब तैः चाहे तेन ताभ्यां तैः चाहे एक हो एक के द्वारा हो दो के द्वारा हो तो बहुतों के द्वारा किंतु प्रचारः एक वचने अतः अत्र एक वचने एव क्रिया भविष्यति यदि अत्र द्विवचने भविष्यति तदा क्रियापि द्विवचने यदि कर्म मध्ये बहुवचनं भविष्यति तदा क्रियायामपि बहुवचनं भविष्यति अन्यथा एकवचनं यथा तत्र अस्ति नाम लिङ्गवचन इत्यादीनां निर्धारणं कर्मणः अनुसारं तत्र भवति प्रचारः करणीयः स्वाध्यायः करणीयः महोदयेन अथवा शिष्येण आदरः करणीयः अर्चकेन यज्ञः करणीयः छात्रेण अभ्यासः करणीयः सांसदेन विकासः करणीयः अस्माभिः संस्कृतेन व्यवहारः करणीयः अस्माभिः सर्वैः वार्तालापः करणीयः अस्माभिः संवादः करणीयः अत्र एवमेव तत्र कर्तृपदे बहुवचनम् अस्ति किन्तु अत्र तत्र कर्म मध्ये एकवचने अस्ति अतः क्रियायामपि एकवचनत्वम् एव भविष्यति स्त्रीलिङ्गे पश्यामः यदा तत्र कर्म पदं स्त्रीलिङ्गे भवति यथा वार्ता लज्जा क्रान्तिः प्रगतिः उन्नतिः युक्तिः संगतिः स्वच्छता निवृत्तिः इत्यादिकं पदं तु अत्र अनेन अनुसारेण अत्रापि करणीया इति भविष्यति नाम करणीया गमनीय खादनीय इत्यादिकं
तत्र अनीय प्रत्ययस्य प्रयोगः स्त्रीलिङ्गे भविष्यति। वार्ता करणीया, तेन वार्ता करणीया, तया लज्जा करणीया, महोदयेन गणना करणीया, कुम्भकर्णेन निद्रा करणीया, अर्चकेन अर्चना करणीया, साधकेन साधना करणीया, भक्तेन आरती करणीया, एवमेव अत्र भविष्यति। क्रमशः नाम वयं पठितवन्तः पूर्वं नपुंसकलिङ्गे, अनन्तरं पुल्लिङ्गे, पुल्लिङ्गे अत्र दृष्टवन्तः, ततः परं स्त्रीलिङ्गे अत्र दृष्टवन्तः। इदानीं मिश्रितरूपेण अत्र दत्तमस्ति। भवन्तः एकम् एकं वाक्यं वदन्तु, न्यूनातिन्यूनं त्रिषु लिङ्गेषु वक्तुं शक्नुवन्ति। अधिकः समयः न गच्छेत्, तदर्थमेव अहं मेलयित्वा एव अत्र कारितवान्। अथवा यदि एकवारं भवन्तः अभ्यासं कर्तुम् इच्छन्ति चेत् अहं कारयामि। तर्हि ध्यानं किं भविष्यति? भक्तेन ध्यानं करणीयम्। ध्यानं करणीयं। प्रगतिः प्रगति करणीया। प्रगतिः करणीया। करणीया। स्नानं स्नानं करणीयं। स्नानं करणीयं। युद्धं युद्धं करणीयं। करणीयं। प्रयत्नः प्रयत्नः करणीयः। सहयोगः सहयोगः करणीयः। सहयोगः करणीयः। सहयोगः करणीयः। चर्चा करणीया। चर्चा करणीया। कीर्तनं करणीया। कीर्तनं करणीयम्। प्रायः भवन्तः ज्ञातवन्तः। एकम् एकं वाक्यं शीघ्रं शीघ्रं वदन्तु, अनन्तरं सुभाषितं पठामः, ततः परं विरमामः। मधुबाला महोदय आरम्भं करोतु। छात्रेण अभ्यासः करणीयः। छात्रेण अभ्यासः करणीयः। शोभनं। गौरव महोदय। छात्रा स्वाध्याय करणीय। छात्रेण, छात्रः न, अत्र कर्तृपदम यत् अस्ति, कर्ता में प्रथमा होगी ही नहीं, क्योंकि यह कर्मवाच्य अथवा भाववाच्य है। वाच्यस्य भेदाः नाम भेदत्रयं भवति। कर्मवाच्यं, कर्तृवाच्यं, भाववाच्यं। कर्तृवाच्य में कर्ता की प्रधानता यथा आङ्ग्लभाषे वाइस महोदय एक्टिव पैसिव भवति। एक्टिव पैसिव भवति केवलम् एक्टिव तदेव पैसिव एव अस्ति। कर्तृवाच्ये अत्र त्रिधा भेदः अस्ति। तदेव कर्तृवाच्ये एंड कर्मवाच्ये भवति। अत्र तदैव न भवति, अत्र त्रिधा भेदः अस्ति। अत्र भाववाच्यमपि अस्ति। अतः तेन ते मत्तः स्वीकृतवन्तः, न तु अहं तस्मात् स्वीकृतवान्। हमसे स्वीकार करके वो अपना बनाए, न कि हम उनसे सीखें। नहीं, पर प्रैक्टिस में है ना इंग्लिश का लोगों को, तो उससे उसको रिजेंबल करके जल्दी अडेप्ट कर सकते हैं। आम् आम् आम्, चिन्ता मास्तु। हाँ, तर्हि सुनील महोदय वदतु वाक्यम्। ह्यः मन्त्रिणा निर्णयः करणीयः। एक बारं ह्यः मन्त्रिणा निर्णयः करणीयः। निर्णयः करणीयः। मंत्रियों के द्वारा निर्णय किया गया। कृतः, तत्र क्ता प्रत्ययस्य प्रयोगः भविष्यति। ह्यः मन्त्रिणा निर्णयः कृतः। यहाँ पर कल करना चाहिए, ये थोड़ा सा कम बैठ रहा है ना। करना चाहिए तो कल करना चाहिए, अथवा एवं मन्ये कदाचित् भवितुं शक्नोति, किन्तु तत्र मन्ये क्ता प्रत्ययस्य प्रयोगः समीचीनतया भविष्यति। तत्रापि त्रिषु लिङ्गेषु भवति, तत्रापि तथैव कर्मवाच्ये भाववाच्ये प्रयोगः भवति। हाँ, ज्योत्स्ना महोदय। प्रतिदिनं संस्कृत माध्यमेन संभाषणः प्रयत्नः करणीयः। संभाषणस्य प्रयत्नः करणीयः अथवा संभाषणं करणीयम्। उत्तमम्। अभिषेक लखेरा महोदय।
बालकं परिश्रम करणीयम्। अरे बालकं कथं भविष्यति भो? तृतीयां वदतु, तृतीयायां। हाँ, बालकेन परिश्रम करणीयम्। हाँ, बालकेन परिश्रमः करणीयः। परिश्रमः पुल्लिङ्गे अतः करणीयः, पूजा स्त्रीलिङ्गे अतः करणीया, आम्। कीर्तनं नपुंसकलिङ्गे अतः करणीयम्। अनुष्ठावर्म। आम् आम्। आम् महोदय, चर्चां करणीया। चर्चां करणीया कि चर्चा करणीया? आम् महोदय, चर्चा करणीया। आम् महोदय, चर्चा करणीया। मय- आम् मया महोदय, त्वं पूजा महोदय। करणीया। अस्माभिः लज्जा करणीया। लज्जा करणीया। अस्तु, हसति बहु। मया पूजा करणीया। पूजा करणीया, सम्यक् शिक्षे। अस्माभिः श्लोकानां चयनं करणीयम्। श्लोकानां चयनं करणीयम् अथवा श्लोकचयनं करणीयम्। उत्तमम्। आनन्दकुमारी कैप्टन महोदय। आं महोदय, अस्माभिः स्वास्थ्यार्थं योगासनं करणीयम्। स्वास्थ्य लाभाय अस्माभिः योगासनं करणीयं। सम्यक्। स्वास्थ्यलाभाय अस्माभिः कार्यसिद्ध्यर्थं परिश्रमः करणीयः। उत्तमम्। अस्माभिः प्रातःकाले पूजा करणीया। भवती नवीनं वाक्यं वदति न? धन्यवादः। एवमेव वक्तव्यं वाक्यं। देवेश कुमार तिवारी महोदय। अस्माकं सुजीत महोदय सिद्धा परिश्रम भवतु। सुजीत मिश्र महोदय। अस्माकं परिश्रम करणीया। अस्माकं वा कुत्र आसीत् भवान्? नो न महोदय। आम् आम् आम्। आमामाम् न महोदय, न महोदय, आमामाम् इति न ज्ञातवान्। न वक्तुम् इच्छति अथवा आम् वक्तुम् इच्छति? तत्र तृतीया विभक्तिः भविष्यति। पुनः वदतु भवान् वाक्यम्। अरे भैया फिर से बोलिए, पुनः वदतु। लज्जा न करणीया। अस्माकं स्थाने किञ्चित् परिवर्तनम्। अहं परिश्रम मया करणीया। आवाभ्याम् अस्माभिः क्या करणीया? अस्माभिः सहयोगः करणीयः। चलतु, पर्याप्तम्। इदानीम् अत्र प्रश्नः अस्ति, अस्माभिः किं किं करणीयं? लक्ष्मी महोदय किमपि वदति। लक्ष्मी टी महोदय, भवत्याः ध्वनिः न आगच्छति। अन्ये अन्तर्जालीया समस्या स्यात् कदाचित्। चलतु तर्हि सुनील महोदय, भवान् वदतु वाक्यम्। अस्माभिः योगासनं करणीयम्। किं करणीयं? अस्माभिः प्रतिदिनं योगासनं अस्माभिः प्रतिदिनं योगासनं करणीयम्। उत्तमं, शोभनं, सम्यक् एव। अस्माभिः स्नानं करणीयम्। अस्माभिः स्नानं करणीयं। के न कृतवन्तः अत्र? हस्तम् उत्थापयन्तु। नहीं किया महोदय अभी। भवतां तु तत्र, महोदय, अहं करोमि। भवान् तु इदानीम् अमेरिकादेशे तिष्ठति न? तत्र तु सायङ्कालः स्यात्। हाँ, अभी तो महोदय यहाँ पे 4:30 हुए हैं सुबह के। तदेव। ज्योत्सना महोदय। आम्। भवती वाक्यं वक्तुं। अस्माभिः प्रतिदिनं स्वाध्यायं करणीयम्। स्वाध्यायः। इदानीं स्वाध्यायः पर्याप्तानि वाक्यानि जातानि न? पर्याप्तवाक्यानाम् अभ्यासः जातः। भवन्तः किं किं पठितुम् इच्छन्ति न? यथा मया रामायणं पठनीयम् अथवा अस्माभिः रामायणं पठनीयं। केवलं मया एव किमर्थं न? किन्तु यदि भवन्तः किमपि व्यक्तिगतरूपेण पठितुम् इच्छन्ति
न तर्हि मया अथवा आवाभ्याम् अथवा अस्माभिः त्वया एवमेव युष्मद्रूपाणामपि त्वया युवाभ्यां युष्माभिः इत्यादीनां प्रयोगं कर्तुं शक्नुवन्ति। रीता महोदय अन्तिमरूपेण वदिष्यति, अनन्तरम् एकं सुभाषितं, ततः परं विरमामः। मया साहित्यं पठनीयम्। भवत्या साहित्यं पठनीयम्। इदानीम् अद्य कः श्रावयिष्यति सुभाषितं?